ृज्या यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु कृष्णा सर्वमाहोरजस्तमः श्रीभगवानुवाचा त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा साजसी चैव तामसी चेति तां शृणु सर्वानुरूपा सर्व श्रद्धा भवति भारता श्रद्धामयोऽयं पुरुषः योयश्रद्ध यजन्ते सात्विका देवान् यक्षराक्षांसि राजसाः एतान् भूतगणां स्थान्ये यजन्ते तामसा युक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थम् भूतग्राममचेतसः माम् चैमान्तशरीरस्थम् तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविदो भवति प्रियः यज्ञस्तपस्तदानम् तेषाम् वेदमिमम् शृणु आहारसात्विका प्रियाः खण्डाङ्ग्लवनात्युष्णा तीक्ष्णरूक्षा विलाहिनः आहाराराजसस्येष्टाः दुःखशोकामयप्रदाः दरसं पूति परयूषितम चयत उत्च्छ